शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवर्णं ध्याय समापार्थसमर्थकृतर्पित्यर्थं अत्येष चेन्नचौधरी नामक सगुणमायलोरोग्य श्री विजय नामक ओम श्रीयायन उमायायन भारत्यायन भरत्यायन सर्वाण्यायन जयायन विजयायन सर्वगदायन कमलायन मायायन मातङ्ग्यायन अपरायण जयन साम्बिकायन सुमगायन मैत्रियायन त्रिनेत्रायन विश्वरूपायन हार्यायन वरियायन सुष्मायन भारतरायण शोभायन सर्वाण्यायन जयायन विजयायन सर्वगदायन महालक्ष्म्यायन महासिद्ध्यायन स्वागायन स्वागायन मनोन्मणयायन त्रिलोककपालयायन उद्भूतायन त्रिशक्त्यायन श्रीपादायन नित्यायन निरञ्जनायन जवान्यायन सत्यायन कामध्यायन कामयायन कान्दायन कामदायन कुलजायन प्रभायन मदनसुन्दरायन श्रीगवर्यायन विशालाक्षायन परम परमेश्वर प्रियंगायन धनलक्ष्म्यायन धान्यलक्ष्म्यायन गजलक्ष्म्यायन वीरलक्ष्म्यायन विजयलक्ष्म्यायन सन्तानलक्ष्म्यायन अष्टलक्ष्म्यायन सन्तोषि मादानं नानाविध परमलपुष्पं समर्पयामि। ओम ब्रह्मणे स्वकाक सन्तोषि माता कदलीफलं काणेवेद्यं समर्पयामि। ओम कात्यायनाय विद्महे कन्याकुमारी तन्नो दुर्गे प्रचोदयात्। सन्तोषि माता कर्पूर नीराञ्जनं दर्शयामि।